अथ श्रीदेवी भागवते महापुराणे द्वादशस्कंधे तृतीय नारद उवाच स्वामीन सर्वजगन्नाथ संशयस्ति मा प्रभो चतकलाज्ञपातका मुच्चेतकेन पुण्येन ब्रह्मरूपः कथं भवेत् देहश्च देवतारूपो मन्त्ररूपो विशेषतः कर्म तच्छ्रोतुमिच्छामिन्यासञ्च विधिपूर्वकं ऋषिश्छन्दोधिदैवम् च ध्यानञ्च विधिवत्प्रभो श्रीनारायण उवाच अस्त्येकम् परमं गुह्यं गायत्री कवचम् तथा पठनाद्धारणान्मत्यः सर्वपापैः प्रमुच्यते सर्वान् कामान् अवाप्नोति देवीरूपश्च जायते गायत्री कवच से ब्रह्म विष्णु महेश्वरा ऋषयोग्यजुस्साथर्वश्छंदंसी नारद ब्रह्म रूप देवोक्ता गायत्री परमाकला तद्बीज भर्ग इेशा शक्ति चतुर्भिरहृदयम प्रोक्तं त्रिभिर्वर्णै शिरस्मृतं चतुर्भिस्या क्षीका पश्चात् त्रिभिस्तु कवचम स्मृतं चतुर्भिर नेत्रमुदिष्ठं चतुर्भिस्या तदस्त्रकं अथ ध्यानं प्रवक्षामि साधकाभिष्टदायकम् मुक्ता विद्रुम हेमनीलधवल्षाई मुखस्तीक युक्ताब्धरत्मुकुटा तत्वा गायत्री वरदायांशक शुभ्रं कपालुणं शंखंचक्रमथारविंदयुगल भजे गायत्री पूर्वत पा साी पा दक्षिणे ब्रह्म संध्या मे पश्चादुतरायां सरस्वती पार्वती मे दिशं पावकी जलशाई या तो धानी दिशम रक्षे दिया तो भयंकरी पावमानि दिशं रक्षेत् पवमानविलासिनि दिशं रौद्री च मे पातु रुद्राणि रुद्ररूपिणि ऊर्ध्वं ब्रह्माणि मे रक्षेदधस्ताद्वैष्णवे तथा एवं दश दिशो सर्वाङ्गं भुवनेश्वरी तत्पदं पातु मे पादौ जङ्घे मे सवितुः पदं वरेण्यं कटिदेशं तु नाभिम्बर्ग्भर्गस्तथैव च देवस्य मे तद्रदयं धीमहि तिजुगल्लयोः धियः पदञ्च मे नेत्रेयम् पदम् मे नप्पातुमे नः पातु मे पदम् मूर्ध्नि शिखायां मे प्रचोदयात् तत्पदम् पातु मूर्धानं सकारः पातु भालकम् चक्षुषी तु विकारार्णोतुकारस्तु कपोलयोः नास पुटम बकाराणोरेकारस्खे तथ निर्धमोष्टं तो यकारस्वधरोष्टकम अकाराणो गोकारस्ुबुकथ ऋकार कंठदेशे तो वकार स्कंधदेशकम सकारो दक्षिण हस्त धीकारो वामहस्तकम् मकारो हृदय रक्षे उदरे तथा धिकारो नाभिदेशे तो योकारस्तुम तथा गुह्यम रक्षत योकार ऊरऊन पदाक्षर प्रकारोजा रक्षे जोकारोजदेशकुफ देशे पद्मुगमक सर्वांगे मे सदावत इदचं दिव्यं बाधाशत विनाशर चतष्टिकलाद्यादाक मोक्ष कारकं उच्चते सर्वपापेभ्यः परं ब्रह्माधिगच्छते पठना श्रवणा द्वादपि गो लभेत इति श्री भागवते महापुराणे द्वादश स्कन्धे